Hello everyone, Namaskaram and welcome. Bala is Parashakti. Bala is the gateway. Bala is the beginning and the end. Bala is the Bala, strength. Bala is love. Bala is innocence. Bala is giving. Bala is the Guru. Not enough words to describe her. Bala Trailokya Vijaya Kavacham is the armor which provides victory in all the three realms, such as waking, dreaming, and deep sleep states, subconscious, conscious, and superconscious states, creation, maintenance, and dissolution, in breath, out breath, and breath hold states. Any triad you can imagine, you can find her there helping you. Just listen, feel, enjoy, fall in love with her. ॐ गङ्गणपतये नमः श्रीमात्रे नमः श्रीगुरुभ्यो नमः हरिः ॐ श्रीभैरव उवाच अधुना ते प्रवक्ष्यामि कवचं मन्त्रविग्रहम् त्रैलोक्यविजयं नाम रहस्यं देवदुर्लभम् श्रीदेव्युवाच या देवी त्र्यक्षरी बाला चित्कला श्रीसरस्वती महाविद्येश्वरी नित्या महात्रिपुरसुन्दरी तस्याः कवचमीशानमन्त्रगर्भं परात्मकं त्रैलोक्यविजयं नाम श्रोतुमिच्छामि तत्त्वतः श्रीभैरव उवाच देवदेवी महादेवी बाला कवचमुत्तमम् मन्त्रगर्भं परं तत्त्वं लक्ष्मीसंवर्धनं महत् सर्वस्वं मे रहस्यं तु गुह्यं त्रिदशगोपितं प्रवक्ष्यामि तव स्नेहान्नाख्येयं यस्य कस्यचित् यद्धृत्वा कवचं देव्या मातृकाक्षरमण्डितम् नारायणोऽपि दैत्येन्द्रान् जघानरणमण्डले त्र्यम्बकः कामदेवं च बलं शक्रो जघानहि कुमारस्तारकं दैत्यमन्धकं चन्द्रशेखरः अवधेद्रावणं रामो वातापिं कुम्भसम्भवः कवचस्यास्य देवेशि धारणात् पठनादपि स्रष्टा प्रजापतिर्ब्रह्मा विष्णुस्त्रैलोक्यपालकः शिवोऽणिमादिसिद्धेशो मघवान् देवनायकः सूर्यस्तेजोनिधिर्देवि चन्द्रस्ताराधिपस्थितः वह्निर्महोर्मिनिलयो वरुणोऽपि दिशां पतिः समीरो बलवान् लोके यमो धर्मनिधिस्मृतः कुबेरो निधिनाथोऽस्ति नैऋतिः सर्वराक्षसान् ईश्वरः शङ्करो रुद्रो देवी रत्नाकरोऽम्बुधिः अस्य स्मरणमात्रेण कुले तस्य कुलेश्वरी आयुः कीर्तिः प्रभा लक्ष्मीर्वृद्धिर्भवति सन्ततम् कवचं सुभगं देवि बालायाः कौलिकेश्वरी ऋषिः स्यात् दक्षिणामूर्तिः पङ्क्तिश्चन्द उदाहृतः बाला सरस्वती देवि देवता त्र्यक्षरी स्मृता बीजं तु वाग्भवं प्रोक्तं शक्तिः शक्तिरुदाहृता कीलकं कामराजं तु फडाशाबन्धनं तथा भोगापवर्गसिद्ध्यर्थं विनियोगः प्रकीर्तितः अकुलकुलमयन्ते चक्रमध्ये स्फुरन्ते मधुरमधु पिबन्ते कण्टकान् भक्षयन्ते दुरतिमपहरन्ते साधकान् पोषयन्ते जयतु जयतु बाला सुन्दरी क्रीडयन्ते ऐं बीजं मे शिरः पातु क्लीं बीजं भ्रुकुटीं मम सौः भालं पातु मे बाला ऐं क्लीं सौः नयने मम
आं इं श्रुति पातु बाला पञ्चाक्षरी मम ॐ ऋं ऋं सदा पातु मम नासापुटद्वयम् ऋं ऋं ऐं पातु गण्डौ ऐं क्लीं सौः त्रिपुराम्बिका ॐ औं अहः मुखं पातु सौः क्लीं ऐं त्रिपुरेश्वरी कं खं गं घं डं करौ मे सौः क्लीं ऐं भगमालिनी चं छं जं झं इं मे पातु बाहु सौः सर्वसिद्धिदा टं ठं डं ढं नं मे पातु वक्षः क्लीं वीरनायिका तं थं दं धं नं मे पातु ऐं कुक्षौ कुलनायिका पं फं बं भं मं मे पातु पार्श्वौ परमसुन्दरी यं रं लं वं पातु पृष्ठं सौः क्लीं ऐं विश्वमातृका शं शं सं हं पातु नाभिं सौः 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 त्रिगुणात्मिका लं क्षं कटिं सदा पातु क्लीं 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 मातृकेश्वरी ऐं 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 पातु लिङ्गं मे भगलिङ्गामृच्छ्वरी ऐं क्लीं गुह्यं सदा पातु भगलिङ्गस्वरूपिणी सौः ऐं ऊरू सदा पातु वेदमाताष्टसिद्धिदा सौः ऐं जानु सदा पातु महामुद्राभिमुद्रिता सौः ऐं क्लीं पातु मे जङ्घे बाला त्रिभुवनेश्वरी ऐं ऐं सौः सौः पातु गुल्फौ त्रैलोक्यविजयप्रदा ऐं ऐं क्लीं क्लीं पातु पादौ बाला त्र्यक्षररूपिणी शिरसः पादपर्यन्तं सर्वावयवसंयुतं पायात्पादादिशीर्षान्तम् ऐं क्लीं सौः सकलं वपुः ब्राह्मी मां पूर्वतः पातु वह्नौ नारायणी तथा माहेश्वरी दक्षिणे व्यान्नैऋत्ये चण्डिकावतो पश्चिमे पातु कौमारी वायव्ये चापराजिता वाराही तूत्तरे पायादीशान्यां नारसिंहका प्रभाते भैरवी पातु मध्याह्ने योगिनी क्रमात् सायं मां वटुकः पायादर्धरात्रे शिवोऽवतु निशान्ते सर्वगा पातु सर्वदा चक्रनायिका रणे राजकुले द्यूते विवादे शत्रुसङ्कटे सर्वत्र सर्वतः पातु ऐं क्लौं सौः बीजभूषिता इतीदं कवचं दिव्यं बालायाः सारमुत्तमम् मन्त्रविद्यामयं तत्त्वं मातृकाक्षरभूषितं ब्रह्मविद्यामयं ब्रह्मसाधनं मन्त्रसाधनम् यः पठेत् सततं भक्त्या धारयेद्वा महेश्वरी तस्य सर्वार्थसिद्धिः स्यात् साधकस्य न संशयः रवौ भोर्जे लिखित्वेदम् अर्चयेद्धारयेत्ततः वन्ध्यापि काकवन्ध्यापि मृतवत्सापि पार्वती लभेत्पुत्रान् महावीरान् मार्कण्डेयसमायुषः वित्तं दरिद्रो लभते मतिमानयशः स्त्रियः य एतद्धारयेद्वर्मसङ्ग्रामे सरिपुञ्जयेत् जित्वा वैरिकुलं घोरं कल्याणं गृहमाविशेत् बाहौ कण्ठे तथा देवि धारयेन्मूर्ध्नि सन्ततम् इह लोके धनारोग्यं परमायुर्यशस्श्रियम् प्राप्य भक्त्या नरो भोगानन्ते याति परं पदम् इदं रहस्यं परमं सर्वतत्त्वेषु ह्युत्तमम् गुह्याद्गुह्यमिमं नित्यं गोपनीयं स्वयोनिवत् हरिः ॐ इति श्रीबालात्रैलोक्यविजयकवचं सम्पूर्णम्। सर्वे जना सुखिनो भवन्तु,
समस्तसन्मङ्गलानि सन्तु। ॐ शान्तिः शान्तिः शान्तिः।